name is K. Krishna Tejaswani. My category is mid junior. Today I am going to say Slokam Vishnu Sahasranamam. ॐ विश्वं विष्णुर्वशकारो भूतभव्य भवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतपावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययपुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवपुरुषोत्तमः सर्वशिवस्थाणुः भूतादिनिधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयम्भू चम्बुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो दाता विदाता धातुरुत्तमः अप्रमेयो ऋषिकेशौ पद्मनाभो मनप्रभुः विश्वकर्मा मनुस्पष्टा सविष्टस्रविरोज्जुवः अग्राह्यश्राष्टकृष्णो लोहिताक्षरप्रथर्दनः प्रभूतस्तिककुग्धामा पवित्रं मङ्गलं परम् ईशानद प्राणद प्राणो ज्येष्ठश्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी देयी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञकृतिराद्भवान्. Thank you.